अभिवादये अहमस्मि लता अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ताप्रसारणे अथ वार्ताः। ऐषमः लोकसभा निर्वाचनम् आलक्ष्य प्रधानमन्त्रिणः नरेन्द्रमोदिनः अद्य जनसभा कार्यक्रमः। प्रथमं तावत् महाराष्ट्रस्य नन्दुबार स्थले तेलंगानाराज्यस्य च महबूबनगर हैदराबाद स्थलयोः जनसभायोजनानन्तरं प्रधानमन्त्री ओडिशाराज्ये कुर्यात् मार्गप्रचारम्। निर्वाचनरणे भाजपेति दलस्य नेतॄणां सजवं प्रचारः जायमानः। अमितशाहः झारखण्डे पश्चिमबंगाले अथ जेपी नड्डाः हरियाणा चण्डीगढ़ स्थलयोः प्रचारदायित्वं सम्भालयेत्। तावत् राजनाथसिंहः दुमका स्थले जनसभां सम्बोधयेत्। गोड्डा स्थले च सः कुर्यात् मार्गीयं प्रचारम्। लोकसभा निर्वाचनमालक्ष्य विपक्षिदलैः अपि क्रियते अनुक्रमं प्रचारः। मल्लिकार्जुन खड़गेः तेलंगाना आंध्रप्रदेश राज्ययोः कुर्यात् सार्वजनिकम् उपवेशनं, तत्रैव राहुल गान्धिः अथ मायावती इत्येषा उत्तरप्रदेशे कुर्यातां प्रचारम्। उच्चतमन्यायालयः अद्य अरविन्द केजरीवालस्य कारागृहात् मध्यवर्ति मोचनविषये स्वनिर्णयं श्रावयितुं शक्नोति। तावत् प्रवर्तननिदेशालयेन एतद्विरुद्धम् उच्चतमन्यायालये शपथपत्रमस्ति प्रदत्तम्। अपि च अन्ते तावत् अक्षयतृतीयायाः शुभे अवसरे अद्य प्रभृति चतुर्धामयात्रा समारब्धा। केदारनाथ गंगोत्री यमुनोत्री धाम्नां द्वाराणि भक्तेभ्यः उद्घाटितानि। तावत् बद्रीनाथ धामद्वारं मे मासस्य 12 दिनाङ्के स्यात् समुद्घाटितम्। साम्प्रतं वार्ताः विस्तरेण। ऐषमः लोकसभा निर्वाचनम् आलक्ष्य प्रधानमन्त्रिणः नरेन्द्रमोदिनः जनसभा कार्यक्रमः अद्य अस्ति। प्रथमं तावत् प्रधानमन्त्री नरेन्द्रमोदी 11:30 वादने महाराष्ट्रस्य नन्दुबार स्थले तदीया प्रथमा जनसभा भवेत्। ततः द्विप्रहरात् पश्चात् तेलंगाना राज्यस्य महबूबनगर हैदराबाद स्थलयोः जनसभाम् असौ सम्बोधयेत्। ततः अनन्तरं प्रधानमन्त्री ओडिशा राज्ये भुवनेश्वरे मार्गीयं प्रचारमपि कुर्यात्। निर्वाचनरणे भाजपेति दलस्य नेतॄणां सजवं प्रचारः जायमानः अस्ति। अत्र क्रमे अद्य अमितशाहः झारखण्डे पश्चिमबंगाले अथ जेपी नड्डाः हरियाणा चण्डीगढ़ स्थलयोः प्रचारदायित्वं सम्भालयेत्। तावत् राजनाथसिंहः दुमका स्थले प्रथमं जनसभां सम्बोधयेत्। ततः अनन्तरं च सः गोड्डा स्थले मार्गीयमपि प्रचारं कुर्यात्। भारते मुस्लिम हिंदू धर्मावलम्बिनां जनसंख्याम् अवलम्ब्य बृहत्तमा सूचना समधिगता। प्रधानमन्त्रिणः आर्थिक परामर्श परिषदा प्रकाशितं प्रतिवेदनानुसारं मुस्लिम धर्मावलम्बिनां संख्या जवीयस्या गत्या समेधिता। तत्रैव हिंदू धर्मावलम्बिनां जनसंख्या अल्पमिता समङ्किता। प्रतिवेदनानुसारं 65 वर्षेषु भारते 43% अधिका मुस्लिम जनसंख्या समेधिता अस्ति। केन्द्रीय मंत्री राजीव चन्द्रशेखरः जनसंख्या विषये प्रधानमन्त्रिणः आर्थिक परामर्श परिषदा प्रकाशितं वक्तव्यम् आलक्ष्य उक्तवान् यत् मुस्लिम समुदायः स्वीयां जनसंख्यां तीव्रतया समेधितवान्। भारतीयैः एतत् गम्भीरतया अवलोकनीयम्। मुस्लिम समुदायस्य एतेन जनसंख्या वृद्धिकारणेन बौद्ध जैन सिख ख्रीस्त समानः अल्पसंख्यक समुदायः अनेकविधेभ्यः लाभेभ्यः वञ्चितः अस्ति। All Indians should seriously ask a few questions, because if one community, and only the Muslim community, has increased its population by such a significant number over the last several years, the questions that need to be asked are serious questions and they need answers. How much of this growth has been because of illegal immigration and conversion? That is an important question to be asked. How much of this growth of one community, the Muslim community alone, is crowding out the other minority communities like Buddhists, like Jains, like Sikhs, like Christians, from the benefits that minorities get from the government of India and state governments?
राष्ट्रपतिभवने द्वितीय नागरिकालङ्करणसमारोहस्य भव्यम् आयोजनं गतदिने सञ्जातम्, यत्र राष्ट्रपतिपदासीना द्रौपदी मुर्मुः पद्मपुरस्कारान् प्रदत्तवती। डॉक्टर वैजयन्ती माला बाली अथ तेलुगुचलच्चित्राभिनेता कोनिडेला चिरञ्जीवी इत्येताभ्यां पद्मविभूषणालङ्करणम् आप्तम्। अथ एशिया महाद्वीपे उच्चतम न्यायालयस्य प्रथम महिला न्यायाधीशपदासीनायै एम फातिमा बीवी इत्येतस्यै मरणात् परं पद्मभूषणं प्रदत्तं गतम्। इत्थं राष्ट्रपतिपदासीनया द्रौपदी मुर्मुवर्यया ह्यः पद्मविभूषण, पद्मभूषण, पद्मश्रीरूपाः आहत्य 67 पुरस्काराः प्रदत्ताः। अवधेयं यत् पद्मपुरस्काराः वस्तुतः देशस्य उच्चतर नागरिकपुरस्काराः भवन्ति। एते पुरस्काराः कला, सामाजिककार्य, विज्ञानाभियान्त्रिकी, व्यापारोद्योग, चिकित्सा, साहित्य, शिक्षा, क्रीडा इत्यादिषु विविधक्षेत्रेषु विशेषसेवार्थं प्रदत्ताः भवन्ति। प्रतिवर्षं गणतन्त्रदिवसस्य अवसरे एतेषां पुरस्काराणां घोषणा भवति इत्यपि अवधेयम्। मालदीव देशस्य विदेशमन्त्री मूसा जमीर इत्यसौ भारतस्य आधिकारिकयात्रायाम् अस्ति। राजधान्यां नवदिल्ल्यां विदेशमन्त्री डॉक्टर एस जयशंकरः मालदीव देशस्य विदेशमन्त्रिणः मूसा जमीर इत्येतस्य गतदिने स्वागतं कृतवान्। द्वयोः नेत्रोः मध्ये प्रतिनिधिमण्डलस्तरीयः संवादः सञ्जातः। ध्यातव्यमस्ति यत् मालदीव देशः हिन्दमहासागरक्षेत्रे भारतस्य प्रमुखः प्रतिवेशी अस्ति। मालदीव देशस्य विदेशमन्त्रिणः मूसा जमीर इत्यस्य एषा भारतीया यात्रा द्वयोः देशयोः द्विपक्षगतसहयोगगतिं संवर्धयेत् इति सम्भाव्यते। भाजपेति दलाध्यक्षः जेपी नड्डा गतदिने उत्तरप्रदेशस्य फतेहपुर स्थले निर्वाचनिकीं जनसभां सम्बोधितवान्। सः उक्तवान् यत् प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे राजनीतेः चलनचरित्रं सर्वमपि सकलतया परिवर्तितं गतम्। तेन इतोपि कथितं यत् गतेषु 10 वर्षेषु देशवासिनः विकसितभारतस्य सङ्कल्पं पूरयितुं सविश्वासम् अग्रे सरन्तः सन्ति। कांग्रेस दलीय महासचिव पदासीना प्रियंका गांधी गतदिने रायबरेली स्थले जनसभां सम्बोधितवती। सा उक्तवती यत् लोकतान्त्रिक प्रशासने प्रथमः अधिकारः कृषकाणां भवति। तया एतदपि उक्तं यत् छत्तीसगढ़ राज्ये यदा तदीयं प्रशासनं शासनं सम्भालयति स्म तदा तु महिलाभ्यः, युवभ्यः च आजीविकां प्रदातुम् अनेके पदक्रमाः उत्थापितं गताः आसन्। उच्चतमन्यायालयः अद्य अरविन्द केजरीवालस्य कारागारात् मध्यवर्तिमोचनविषये स्वनिर्णयं श्रावयितुं शक्नोति। तावत् प्रवर्तननिदेशालयेन एतद्विरुद्धम् उच्चतमन्यायालये शपथपत्रमस्ति प्रदत्तम्। उत्तराखण्डवर्तिनी अरण्यक्षेत्रे दाहकारणेन जाताः विविधघटनाः आलक्ष्य शीर्षन्यायालये प्रविष्टायां याचिकायां वादश्रवणम् अभवत्। शीर्षन्यायालयेन हि एतत् चिन्ताजनकं संसूचितम्। याचिकाकर्त्रा तत्र कथितं यत् प्रतिवर्षम् उत्तराखण्डे अन्येषु पर्वतीयक्षेत्रेषु च एतादृश्यः दावानलघटनाः भवन्ति, परं न कापि दीर्घकालिकी नीतिः एतदर्थम् उपकल्पिता अस्ति। उत्तराखण्डप्रशासनेन एतस्मिन् प्रकरणे एतावता कृतस्य कार्याचरणस्य मध्यवर्ति प्रतिवेदनं न्यायालये प्रस्तुतं। तावत् एतस्मिन् प्रकरणे वादश्रवणम् आगामि बुधवासरे भविष्यति। भारतीय चिकित्सानुसंधान परिषदा देशे कुपोषण, पीनत्वं, हृदयरोगादिकं च निवारयितुम् आहारानुशंसा परामर्शाः निर्गताः सन्ति। भारतीय चिकित्सानुसंधान परिषदा अनुसारेण पुष्टिप्रदभोजनस्य सेवनेन मधुमेह प्रकारद्वयस्य, रक्तचापस्य, हृदयरोगादीनां च असंक्रामकरोगाणां क्षतिस्तरं 80% न्यूनीकर्तुं शक्यते। अचिरादेव भारतेन सौरोर्जा समुत्पादक देशेषु बृहान् अभिलेखः सृष्टः अस्ति। भारतं 23,200 जापान देशं पृष्ठीकृत्य विश्वस्य तृतीयः बृहत्तमः सौरोर्जा समुत्पादकः देशः जातः। वैश्विकोर्जा क्षेत्रे कार्यं साधयता
एम्बर इत्येतेन शोधसंस्थानेन वैश्विक विद्युत् समीक्षा इति शीर्षकेण स्वकीये प्रतिवेदने लिखितं यत् भारतं पञ्चमबृहत्तमार्थव्यवस्थातः विश्वस्य तृतीयबृहत्तमार्थव्यवस्थायुतं राष्ट्रं भवितुं तीव्रगत्या प्रवर्धमानमस्ति। सम्प्रति विश्वस्य 10 बृहत्तमार्थव्यवस्थायुतेषु देशेषु भारतम् एकतमम् अस्ति। अक्षय तृतीयायाः शुभे अवसरे उत्तराखण्डे स्थितस्य विश्वप्रसिद्धस्य बाबा केदारनाथ धाम्नः द्वारम् अद्य प्रभृति अर्चनार्थं वैदिकमन्त्रोच्चारपुरस्सरम् उद्घाटितं जातम्। एतदर्थं मन्दिरं 40 क्विण्टल् भारमितैः पुष्पैः सज्जितम् आसीत्। एतत् समेत्य गंगोत्री यमुनोत्री धाम्नोः द्वारे अपि अद्य प्रभृति उद्घटिते जाते। तत्रैव बद्रीनाथ धाम्नः द्वाराणि मे मासस्य 12 दिनाङ्के ब्राह्ममुहूर्ते उद्घाटयिष्यते। एतदनन्तरं श्रद्धालवः उत्तराखण्डस्य चतुर्धाम्नां यात्रां कर्तुं शक्ष्यन्ति। एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।